जय श्री कृष्णा, राधे राधे। सर्व स्नान आदि पवित्र हो जाएं, तब जब सहस्रनाम स्तोत्र पाठ करना हो अथवा शस्त्रासन करना हो, श्री विष्णु जी की प्रतिमा को अपने सम्मुख किसी काष्ठ पीठ आदि पर यथाविधि स्थापित कर लें। अपने बैठने का आसन भी लगा लें। पूजन आदि की सभी सामग्री को यथास्थान रखकर अपने आसन पर पूर्वाभिमुख या उत्तराभिमुख बैठ जाए। दीपक जलाकर पूर्वाभिमुख रख दें और हाथ धो लें। दीप ज्योति नमोस्तुते कहकर पुष्प अर्पित क्रम साक्षी दीपक का पूजन कर लें। तिलक लगा लें अथवा निम्न मंत्रों से आचमन करें। ओम केशवाय नमः, ओम नारायण नमः, ओम माधवाय नमः तथा ओम ऋषिकेशाय नमः कहकर हाथ धो लें। निम्न मंत्रों से अपने ऊपर जल छिड़ककर मार्जन कर लें। ओम अपवित्र पवित्रो वा सर्वस्थां गतो अपि वा ये स्मरते पुंडरीकाक्ष बाह्यभ्यंतर शुचि। ओम पुंडरीकाक्ष पुनातु, ओम पुंडरीकाक्ष पुनातु, ओम पुंडरीकाक्ष पुनातु। तदंतर दाहिने हाथ में जल, पुष्प अथवा अक्षत लेकर निम्न संकल्प करें। ओम विष्णु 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 श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञः पर्वतमानस्य ब्राह्मणो द्वितीये प्रादे श्री श्वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलि प्रथम चरणे जम्बूद्वीपे भारतवर्षे आर्यवर्त देशे। अपना जो जहाँ रहते हैं उसका वो लिख लें। श्री विष्णु प्रीत्यर्थे सहस्रनाम स्तोत्र पाठ हम करिष्ये। हाथ का जल अक्षत छोड़ दे। कार्य की निर्विघ्न सिद्धि के लिए श्री गणेश जी का स्मरण करें। नीचे लिखे मंत्रों से मंत्रोपचार या मानस पूजन करके स्त्रोत का पाठ करना चाहिए। ओम लम पृथ्व्यात्म गंधम परिकल्पयामि। प्रभु में पृथ्वी रूप गंध आपको अर्पित करता हूँ। ओम हेम आकाशात्मक पुष्प परिकल्पयामि। प्रभु में आकाश रूप पुष्प आपको अर्पित करता हूँ। ओम यम वायवात्मक धूपम परिकल्पयामि। प्रभु में वायुदेव के रूप में धूप आपको प्रदान करती हूँ। ओम रम वाहनात्मक दीपम दर्शयामि। प्रभु में अग्निदेव के रूप में दीपक आपको प्रदान करता हूँ। ओम वम अमृतात्मक निवेदम निवेदामि। प्रभु में अमृत के समान निवेदे आपको निवेदन करता हूँ। ओम सोम सर्वात्मकम सर्वोपचारम सर्वप्रयामि। प्रभु में सर्वात्मा के रूप में संसार के सभी उपचारों को आपके चरणों में समर्पित करता हूँ। भगवान की यह मानस पूजा होती है। कोई भी सामग्री या कोई भी चीज़ नहीं रहे तो हम इससे भी पूजा कर सकते हैं। भगवान भावना के भूखे होते हैं। सहस्त्रार्चन करते समय उपलब्ध सामग्रियों से उपचार या मंत्रोपचार पूजन करने चाहिए। तदर्थ सहस्रनाम मुरली प्रत्येक नाम मंत्र से सामग्री विष्णु जी के ऊपर चढ़ाएं। स्त्रियों तथा जिनका उपयोग नहीं हुआ उन्हें प्रत्येक नाम के पहले ओम के स्थान पर श्री शब्द का प्रयोग करना चाहिए। श्री विष्णुवे नमः ऐसे कहना चाहिए। श्री परमात्मा नमः। श्री वैष्णव सहस्रनाम स्तोत्रम प्रारंभ। यशे स्मरण मात्रे जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णु परम विष्णुवे नमः। समस्त भूतानामादिभूताय भूवर्ते अनेक रूपाय विष्णु परम विष्णुवे। वेंस्पायनुवाच सूर्त्वाधर्मान्येषु पावनानि च सर्वसै दुष्टर सान्त्वनं पुनरभासित। दुष्टर्वाच किमेकदेवतं लोके किं वाप्येकं प्रायणं स्तुवन्तः कं क्रमशः पापन्यो मना शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जनं जन्तुजनं संसारबन्धनात्। श्रीभिसंवाच जगत्प्रभुं देवदेवन्तं पुरुषोत्तमं स्तुवनां सहस्रेण पुरुषस्तोतितं तमेव चार्चयितं भक्त्या पुरुषमव्ययं ध्यायनस्तुवनमस्यञ्च यजमानस्तमेव च। अनादिनिन्दनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्माण्डे सर्वधर्मज्ञे लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं यस्य मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षस्तुवन् सदा। परमयो महतेज परमयो महतपः परमयो महद्ब्रह्मा परमय प्रायणं पवित्राणां पवित्रमयो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो पिता। एतत् सर्वाणि भूतानि भवन्तः आदिवाग्मे यस्मिंश्च प्रलये यान्ति पुनर्योक्षे। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णूनां सहस्रं शृणु पापभयापहम्। यानि नामानि गुणानि विख्यातानि महात्मनं ऋषिभिपरिगीतानि तानि वक्ष्यामि बुधे। ॐ श्री विश्वं विष्णु वष्टकारो भूतभवे भवत्प्रभु भूतकृद् भूतवरदो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अवय पुरुषः साक्षी क्षेत्रोऽक्षरे च योगो योगविद्यां नेता प्रधान पुरुषे स्व नारसिंह श्रीमान् केशव पुरुषोत्तम सर्व सर्व शिव स्थाणु भूतादीनि निर्वय शंभो भावनो भर्ता प्रभु प्रभुरीश्वर। स्वयंभू शंभुरादित्य पुक्षराक्षो महास्वनम अनादिनिंदनो धाता विधाता धातुरत्मय अप्रमेय ऋषिकेशे पद्मनाभो अमर प्रभु विश्वकर्मा मनुस्त्वष्टा स्तविष्ट स्तविरोधुर्वे आग्रहं शाश्वत कृष्णलोहिताक्ष प्रतधरण प्रभुत स्त्री ककुब्धाम पवित्र मंगलम परम ईशान प्राणदय प्राण ज्येष्ठ श्रेष्ठ प्रजापति हीण गर्भो भूगर्भो माधो मधुसूदन ईश्वरो विक्रमी धर्मी मेधा विक्रमय क्रमय अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान सुरेश शरणं शरणं विश्वरेता प्रजावह समस्रो प्रत्यय सर्वदर्शन। अजय सर्वेश्वर सिद्ध सिद्धि सर्वाधिरुच्यते वर्षा कपिर्मयात्मा सर्वयोगिनी सर्तः वर्षु वर्षुमना सत्य समात्मा समितं समय पुंडरीकाक्षो वर्षकर्मा वर्षा करती रुद्रो बहुसरा बहुरु विश्वयोनि शुचि सर्वामृत शाश्वत इष्टानुवारो महातपा सर्वज्ञ सर्वविद्वान् विश्वक्सेन जनार्दन वेदो विद्विद्विङ्गो वेदांगो वेदविद कवि लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कर्ता कर्तः चतुरात्मा चतुर्वेश चतुर्दृष्ट चतुर्भुज म्रांजिष्णु भोजन भोक्ता सहिष्णु जगदादिजय गो विजय जेता विश्वयोनि पुनर्वसु। उपेन्द्रो वामन परांशुर्मोघ सुचिरुजित रहतीन्द्र संग्रह स्वर्गोत्तरतात्मा निमो यम वेदो वेदय सदा योगी वीरो माधो मधु अतीन्द्रो महामोयो महाउत्सव महाबलय महाबुद्धि महावीर्यो महाशक्ति महादुति अंधिरेश्वपुम श्रीमान में आत्मा महादिदृक मे श्वासो मही भर्ता श्रीनिवास संतान गति अमृत अनिरुद्ध सुरानंदो गोविंदो गोविंदाम पति मर्चिद्रमणो हंस सुपर्णो भुजगोत्मय हिरण्यनाभ सुत्पा पद्मनाभ प्रजापति अमर्त्य सुहृदय सिंह संदाता संधिमान स्त्रय ज्योतिर्मृष्ण शास्ता विश्रुरात्मा सुराधिका। गुरु गुरुत्मा धाम सत्य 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 पराक्रम है निमिषो निमिषत्रगिवाचस्पति रुद्रारधि अग्रणी ग्रामणी श्रीमान्यायुनेता स्मरण सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात वर्ता निवृत्तात्मा संवर्त संप्रमर्दन समृत को वर्णिलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वदृग विश्वभू सत्कर्ता सत्कर्ता साधु नारायणो नर असंख्यो प्रमेय आत्मा विशिष्ट विशिष्ट कुर्श शुचि सिद्धार्थ सिद्धि संकल्प सिद्धि सिद्धि सात्म वर्षाई वर्षो विष्णु वर्ष पर्वो वर्षोद्र वर्धनो वर्धमान च विविक्त श्रुति सागर। सुभजो दुर्धरो वागामी महेंद्रो वसुदो वसुनेक रूपो बृहद्रूपो सिपिविष्ट प्रकाशन ओजस्तेजो दुतिद्र प्रकाशात्मा प्रतापन हृदय स्पष्टाक्षरो मंत्रश्चंद्र सुभास्कर दुति अमृता सुद्भावो भानु सस बिंदु सुरेश्वर औस्तम जगत सेतु सत्य धर्म पराक्रम भूत भव्य भवनाथ पवन पावनो नल कामा काम कर्त कांत काम काम प्रदय प्रभु योगाधिकर दुर्गवर्तनेक मायो महासन अदृश्यो व्यक्त रूप शस्त्रजिदनंत जित इष्टो विष्ट शिखंडी न सो वर्ष क्रोधा क्रोध करता विश्व बाहु महीधर अच्युत प्रथित प्राण प्राण दो वासुनुज पमामनि दिष्टान प्रमत प्रतिष्ठित स्कंद स्कंदरो ध्रुवारुदो वायुवाहन वासुदेव बृद्धभानु हृदिदेव पुरंदर अशोक स्थान स्तार सुर सुरजनेश्वर अनुकूल सत्तावर्त पद्मी पदम निवेशन पद्मनाभो वृंदाक्ष पदम गर्भ शरीर भरत महिद्रुवरदात्मा महाक्षो गुरुध्वज तुल सर्वो भीम समय हरि सर्वलक्षण लक्षण लक्ष्मीवान समिति जय वृक्षो रोहितो मार्गो हेतु दामोदर सही महिद्रो महागो वेगवान मितासन है। उद्भय शोभणो देव श्री परमेश्वर कर्णम कारणम कर्ता विकर्ता गहनो गुह व्यवसाय व्यवस्थान समस्थान स्थानो दूर्व प्रद्र परमस्पष्ट तुष्ट पुष्ट शुभेक्षण रामो विरामो वीर्जो मार्गो ने न्यो ने वीर शक्तिमतां श्रेष्ठो धर्मो धर्म विद्युतमय वैकुंठ पुरुष प्राण प्राणदय प्रणव परथु। हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्दोक्षजः। ऋतु सुदर्शन काल परमेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्व दक्षिण विस्तार विस्तारस्थाणु प्रमाणं बीजं व्ययम् अर्थो नर्थो महाकोशो महाभागो महाधन। अनिवर्णस्तविष्टो बुद्रुमो महामख नक्षत्रनमी नक्षत्री समय शाम समीन ज्ञयुजो महेजेश कर्तु सत्रं सतां गति सर्वदस्विमाक्ता सर्वज्ञानमुत्तम सुवर्थस्मक सुक्ष सुगोस सुक्त सुहर्त मनोहरजित क्रोधो वीरभाव विदारण सपान सर्वस्व व्यापी नेकात्मा नेक्रम कर्तव्य स्रो वस्लो वस्सी रतन गर्भोधनेश्वर धर्म कुधर्मेश दक्ष तक्षमाक्षम अभिज्ञाता सहस्रासु विधाता कर्तलक्षण गभस्ति निमिस्तवस्त सिंहो भूत महेश्वर आदिदेवो महादेवो देवस्व देवव्रत गुरु। उत्तरोगोप्ति गोप्ता ज्ञान गम्य पुरातन श्रीभूत वरदोक्ता कपीन्द्रो भूरि दक्षिण समोपम प्रत्यय सौम्य सुपुरजित पुरजित पुरुषोत्तम विनियोजे सत्य संतोदाश्रय संतवानपति जीव विनीता साक्षी मुकुंदो अमित विक्रम अम्बो निधिनात्मा महोदधि सयुवंत अजो महावय स्वभायो जिता मित्र प्रमोद आनंदो नंदो नंद सत्य धर्मात्र विक्रम महर्षि कपिलाचार्य कर्तव्य में धनीपति तिरुपति स्त्री दशादक्ष महासंग करतान करते महावरो गोविंद सुसेन कनकांग दी गुयो गंभीरो गणो गुप्त कर गदाधर। वेदास्वांगो जित कृष्णो दृढ़ संकृष्णो अच्युते वर्णो वारुणो वक्ष पुष्राक्षो महामना भगवान भगानंदी वनमाले लायुदया द्वितीय ज्योतिर्देश सतमय सुद्वास खंड पर सुधारणु द्रवीण परदह दिविज प्रकर्ष द्रव्यासो वाचस्पति रेवनी जति सामासाम गसाम निर्वाण बेस्यम बिस्क संन्यास करचम शांतो निष्ठा शांति प्रायणम बांग शांति दृष्टा कुमुदय कुमुदय गोविता गोप्त्री गोप्ता वर्ष भागशो वर्ष प्रिय अनिवर्त निवर्तात्मा संक्षिप्त स्वयं कर शिव श्रीवत्सवाक्स श्रीवास श्रीपति श्रीमतांबर है। श्रीधर श्री स श्रीनिवास श्रीनिधि श्री विभावन श्रीधर श्रीकर श्री श्रीमालोक्त्राक्ष स्वक्ष स्वंग सत्तानंदो नंदी ज्योति गणेश्वर विजितात्मा विद्यतात्मा सत्कर्ति संशय उदीर्ण प्रत्यक्ष चक्षुरनिश शास्त्र स्थिर विषय भूषणो भूति विशोक शोकनाशन अर्चिष्मान अर्चित कुंभो विशुद्धात्मा विशोधन निरुद्धो प्रतिरथ प्रद्युम्नो मित विक्रम कालनेमि निहा विरह सोरी सूर्येश्वर त्रिलोकात्मा त्रिलोकेश केशव केशाहारी कामदेव कामपालय कामी कांत कर्तागम अंधेश वपु विष्णु वीरो अनंतो धनजय। ब्रह्माणो ब्रह्मकृत ब्रह्मा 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 विवर्धनं ब्रह्मा ब्रह्माणो ब्रह्मी ब्राह्मज्ञो ब्राह्मण पीरि महाकर्मो महाकर्मा महातेजा महोरगय महाक्रतु महायज्वा महायुगो महावि सत्वस्त्वैर्पिस्त्रोत्तम स्तुति स्तुतो रणप्रिय पूर्ण पुर्यता पुण्य पुण्यकृति रामे मनोजवस्थित करो वसुरेता वसुरता वसुपर्दय वसुपर्दो वसुदेव वसुवर्षमुना सद्गति सत्कृति सता सत्बुद्धि सत्यपरायण सुरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतवासो वासुदेव सर्वासु नीलो नलः दृपा दृप्तो दृप्तो द्रुदोऽथ पराजितः। विश्वमूर्ति महामूर्ति दीप्तमूर्ति महान अनेकमूर्ति व्यक्त सतमूर्ति सतानन एको अनेक पदमुनन्तं लोकबन्धु लोकनाथो माधव भक्तवत्सल सुवर्णो हेमाङ्गो वारसनां चंदनांगदी विराविसम शून्योकर्ता शिचलश्चलः मानी मान्दो मान्यो लोकस्वामी त्रिलोकदर्क सुमिदो मेधजो धन्य सत्य मेधाधराधर तेजो वर्षो द्युतिधर सर्वशस्त्रं भृतां वरः प्रग्रो निग्रो व्यग्रो नेक्षङ्गो गदाकर्ष चतुर्मूर्ति चतुर्भाव चतुर्व्यः चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेदिक विद्पातः। समावर्तो निवर्तात्मा दुर्यो दुर्तिकर्म दुर्लभो दुर्गमो दुर्गो दुर्वासो दुरारिः भंगो लोकसार्गस्तुनस्तुन्तु वर्धन इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागम उद्भव सुन्दर सुन्दरतनाभ सुलोचनम् अर्कोवासं शृङ्गी जयन्त सर्वविजयी सर्व सुवर्णबिन्दुरक्षोभे सर्वागी सुरेश्वर महार्दो महाघृतो महाभूतो महानदी कुन्दः कुन्द्र कुन्दः प्रश्ने पावनो नीलः अमृतोऽस्ववृत्वपु सर्वज्ञ सर्वोन्मुख सुलभ सुवर्त सिद्ध शत्रुतापनः न्योग्रोधुम्ब्रसुश्चाणुरान्ध्रिणी सुदनः सहस्राशी सप्तजीव सप्तधा सप्तवाहन मूर्तिरंगो चिंत्यो भयकृत बेनासन अणुव्रत कैसे स्थूलो गुणबनि गुण महान अधर्त स्वधर्त स्वास्य प्रांग वंशो वंशवर्धन बार प्रतीत कृत योगी योगी से सर्व काम अश्म श्रमण साम सुपर्ण वायुवान धनुधरो धनुर्वेदो दंडो दमयता दमय अपराजित सरसो नियंता नियंता नियमो यम है। सत्वान सात्विक सत्य सत्यधर्म प्रायण अभिप्राय प्रिय हरि प्रिय प्रीतिवर्धनम विहाय शक्ति ज्योति सुरुचि हूर्त भगुस रवि विलोचन सूर्य सविता रवि विलोचना। अनंतो उद्भोक्ता सुखदोनिक जो गर्ज निवर्ण सदामर्षि लोकाधिष्ठान अद्भुतम सनातन सनातनतम कपिला कपिल स्वस्ति स्वस्ति कर स्वस्ति स्वस्ति बुक स्वस्ति दक्षिण रौद्र कुंडली चक्र विक्रम शासन सप्ताति की सबसे शिशि सर्वधिग्रह कुर पेसलो दक्षिणो दक्षिण समीनाम रय पुदित्मा वे पुण्य सर्वन करते उत्तरायण दुष्कृतिया पुण्य दोष नाशन विराह दक्षिण संतो जीवन परिवस्थित अनंत रूपो अनंत सृजित मनु बयावे सुरास्म गभीरात्मा विदिशो व्याधिशो दिशे अनादिर्भुभ्रो लक्ष्मी सुबीरो रुचिरांग जन्मो जन्माद भीम भीम पराक्रम आधार नीलो दाता पुष्पा सपजाग्र दुर्ग सत्पताचार प्राण प्रमाणम प्राण नीले प्राण भरत प्राण जीवनम तत्वम तत्वेदात्मन जन्म मृत्यु जराति रुस्ताद सविता परबिमताम है योग्य प्रतियोगान ज्ञ बुद्धि साधना ज्ञान कर मुना देव च आत्मनि समझाता वेखान साम ज्ञान देवकी नंद श्रेष्ठा स्थिति पाप नाशन शंख चक्री सांग्र गंधवा गदाधर रथंग पाणी रक्ष सर्व प्राणोयुध ओम सर्व प्राणोयुध श्री नमः इति। फलश्रुति इतिदं कीर्तनस्य केशवस्य महात्मने नामानां सहस्रेण दिव्यनाम प्रकीर्तितं यदं शृणुयान्नित्यमश्चापि प्रकीर्तितं न शुभं प्राप्नुयात् किञ्चित् सोमपुत्रे च मानवे वेदान्तो ब्राह्मण क्षत्रिय विजयी भवेत् वैश्यधन समृद्धि सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थी प्रचार्थमाप्नुयात् कामनाकामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् सदोत्थाय शुचिमान् सहस्रं वासुदेव नामा नित्य प्रकीर्तिते। इसे प्राप्नोति विपुलं ख्याति प्रधानमिचलं श्रीमाप्नोति श्रीप्राप्नोतं न भवे किञ्चिदाप्नोति वीर्य तेजसे वन्दति भवति रोगो द्युतिमान् बलरूपगुणान्वित रोगात् मुच्यते रोगात् बन्धुमुच्यते बन्धनात् भयान् मुच्यते पीतत् मुच्यते आपदः दुर्गाणिते रतैषु पुरुष पुरुषोत्तम सत्त्वनाम सहस्रनित्य भक्ति समन्वित वासुदेवाश्रमर्ते वासुदेव प्रायण सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां शुभ विद्यते कविचितः जन्ममृत्युजरा व्याधिभयं नोपजायते। इमं शिवं ध्यान श्रद्धा भक्ति समन्वितं युजन्मा सुख शांति श्रीरति श्रीमति कृतिभिः न क्रोधो न च मात्रस्य न लोभो न शुभामति हे भवन्ति कटपुण्यानां भक्तानां पुरुषोत्तमः दोषचन्द्रनक्षत्रखं दिशो महोदधि वासुदेवस्य वीरेण विद्यातन् महात्मने ससुरासुरगन्धर्वस्य राक्षसं जगदस्य वर्तद्यं कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धिसत्त्वं तेजोबलं धरति वासुदेवात्मनुसत्रं सत्रैव च सर्वगामनाचारं प्रथम परिकल्पते आचार प्रबोधर्मदर्श्य प्रभुरुच्यते। ऋषे पितरो देवा महाभूतानि दात वै जगमा जंगम चेदम जगनारायण उद्भवम योग ज्ञानम तथा संख्या विद्या शिल्पादि कर्म च वेदशास्त्राणि विज्ञानम च सर्व जनार्दनात् एको विष्णुमयद्भुत पृथक् अनेक से त्रिलोकान्मय भूतात्मा भुक्ते विश्वभुवे इमं भगवतो विष्णु कीर्तितं पठति शतपुरुष श्री प्राप्तुं सुखानि च विश्वेश्वरमजं देव जगत प्रपाप्यं भजन्ति पिक्षराक्षं न ते यान्ति प्राभम्। ओम तत्सत् श्री महाभारते सहस्राय सहितां वैशाख्य मुनि अनुनाशास्किने पर्वणि भीष्म युधिष्ठिर संवादे श्री विष्णु दिव्य सहस्रनाम स्तोत्र। हरि श्री तत्सत हरि श्री तत्सत हरि श्री तत्सत। जय श्री राम, जय श्री राधे राधे, जय श्री कृष्णा, राधे राधे।